शिवाय। ॐ नमः शिवाय। बिल्वाष्टकं त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाकैर्बिल्वपत्रैश्च अच्छिद्रौ कोमलैः शुभै तव पूज्यां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्रेषु तटाके वनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेधशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पणम्। एकञ्च बिल्ववृक्पत्रैश्च कोटियज्ञफलं लभेत् एकञ्च बिल्वपत्रञ्च कोटियज्ञफलं लभेत्। महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासञ्च कालभैरवदर्शनम् गयाप्रयागौ दृश्या च एकबिल्वं शिवार्पणम्। उमया सह देवेशां वाहनं नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पणम्। ॐ नमः शिवाय। ॐ नमः शिवाय। बिल्वाष्टकं सम्पूर्णम्।